recording are येनाक्षरसमां न्यायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनिने नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रारन्ति च नैपुण्ये महर्षिभिर्दिवं तौष्टुभ्यमानोऽप्यगुणो विभुर्विजयतेतरम्। परिस्कन्ध प्राच्यभरतेषु इति सूत्रं समाप्तं। प्रतिस्तब्ध निस्तब्धौ च इति सूत्रं प्रचलति। तत्र प्रचलति इति न, वस्तुतः तस्य विवरणमपि मया कृतं। प्रतिस्तब्ध निस्तब्धौ इति तर्हि ततः पूर्वं स्तम्भेः इति सूत्रं तत्र अस्माभिः स्मृतं। स्तम्भेः इति सूत्रेण तत्र किं भवति इति, स्तम्भेः इति सूत्रेण षत्वं भवति स्म प्रतिस्तब्ध इत्यत्र, अथवा निस्तब्ध इत्यत्र किं भवति स्म, स्तम्भेः इति सूत्रेण तत्र षत्वं भवति स्म, परन्तु तत्र षत्वं न भवति, तत्र षत्वनिषेधः कृतः प्रतिस्तब्ध निस्तब्धौ च इत्यत्र। तेन सह पुनः छषस्ततूर्धूर्धः इति सूत्रेण तत्र किं भवति, निष्ठा तकारस्य स्थाने थकारादेशः, तेन सह धातोः भकारस्य स्थाने जस्त्वं भूत्वा बकारः च जातः। तर्हि बकारः च भूत्वा तत्र एवमस्ति, प्रतिस्तब्धः इति तत्र रूपम् अभवत्। एवं तस्मात् सुप्रत्ययरुत्वे विसर्गे प्रतिस्तब्धः इति तत्र रूपं भवति। एवं तत्र प्रक्रिया भवति इति किञ्चित् वक्तव्यमासीत् ह्यः। तर्हि तत्र झषस्थथोर्दोर्धः इति सूत्रेण विषयद्वयं। तर्हि एवं कृत्वा एवमेवं नि उपसर्गपूर्वक समानमेव भवति। नि उपसर्गपूर्वक स्तम्भधातोः एवमेवं भवति। तत्र नि इति उपसर्गः भवति इति भेदः अस्ति, अन्यत् किमपि नास्ति। तत्र निस्तम्भता इति भवति, तदनन्तरं एवं निस्तभता इति भवति, तदनन्तरं पुनः तत्र तकारस्य स्थाने धकारादेशः भवति, तर्हि निस्तभ इति भवति। तदनन्तरं पुनः केवलं स्मरणार्थम् एकवारं वदामि तावदेव, निस्तभ, तदनन्तरम् एवं रूपं भवति, निस्तब्ध, निस्तब्धः इति रूपं भवति, एवं निस्तब्धः इति रूपं भवति। एवं रूपद्वयं तत्र अस्ति। तावदेव तस्मिन् विषये वक्तव्यमस्ति। तदनन्तरं वयम् अत्र षत्वं न अग्रिमसूत्रं प्रति गच्छामः। दिवो अविजिगीषायाम् इति अग्रिमं सूत्रं। दिवो अविजिगीषायाम् इति सूत्रमस्ति 3028। दिवो अविजिगीषायाम् इति अस्ति। तत्र एवमस्ति, दिवः अविजिगीषायाम् इति द्विपदं सूत्रमस्ति। न जेतुमिच्छा जिगीषा, जिगीषा इति अस्ति, विशेषेण जेतुमिच्छा विजिगीषा, न विजिगीषा अविजिगीषा इति अस्ति। न विजिगीषा अविजिगीषा तस्याम् अविजिगीषायाम् इति सप्तमी एकवचनं। तर्हि दिवः इति पञ्चमी एकवचनं, अविजिगीषायाम् इति सप्तमी एकवचनं, सप्तमी एकवचनं। तर्हि एवमस्ति, तत्र दिवधातु, दिवधातु नानार्थः धातुः अस्ति, अनेकार्थः धातुः अस्ति। दिवधातोः विजिगीषा इत्यपि एकः अर्थः अस्ति, विजिगीषा इत्यपि एकः अर्थः अस्ति। तम् अर्थं विहाय अन्येषु अर्थेषु इति अर्थः अविजिगीषायाम् इति।
दिवः दिवधातोः अविजिगीषायां यदा यदि वयम् अत्र पश्यामः अहं दर्शयामि तत्र दिवधातोः पश्यतु बहवः अर्थाः सन्ति इतः पूर्वं वयं दृष्टवन्तः यदा पश्यतु तत्र किं किं क्रीडा विजिगीषा व्यवहार द्युति स्तुति मोद मत स्वप्न कान्ति गदिषु इति अस्ति एतेषु अर्थेषु तस्य प्रयोगः भवति एतेषु अर्थेषु भवति तर्हि अत्र विजिगीषा इति अर्थं त्यक्त्वा विजिगीषा इति अर्थं त्यक्त्वा अन्येषु अर्थेषु विजिगीषा इति अर्थं त्यक्त्वा अन्येषु अर्थेषु किं भवति तत्र दिवधातोः किं विधीयते तत्र निष्ठातस्य नकारः निष्ठातः नकारः स्यात् इति तत्र अन्य सर्वं यथा पूर्वम् अनुवृत्तिः अस्ति अष्टमाध्यायस्य द्वितीयपादस्य सूत्रं निष्ठातः नः इति अनुवर्तते रदाभ्यां निष्ठातः इति सूत्रं नः इत्यपि तस्मादेव सूत्राद् नः इति रदाभ्यां निष्ठातः इति तत्र इति अनुवृत्तिः दिवः निष्ठातस्य नः किं भवति दिवः उत्तरस्य निष्ठातकारस्य नकारादेशः भवति अविजिगीषायाम् अर्थे इति अस्ति तत्र एकः अर्थः अत्र सिद्धान्तकौमुद्यां दिवः निष्ठातस्य स्यात् अविजिगीषायां नः स्यात् अविजिगीषायाम् इति अस्ति तावदेव अस्ति मनोरमायां तदेव तस्य विवरणं किञ्चित् दत्तमस्ति तत्र एवमस्ति तस्य एतत् पश्यामः विजिगीषायां तु द्यूतम् इति अस्ति द्यूतस्य विजिगीषया प्रवृत्तेः इत्यर्थः यत्र विजिगीषा अर्थः भवति तत्र दिवधातुतः द्यूतम् इति रूपं भवति कारणं तत्र विजिगीषा भवति द्यूतक्रीडा अस्ति द्यूतक्रीडायां विजिगीषा भवति तत्र विजिगीषार्थः भवति विजिगीषार्थः भवति इति कृत्वा द्यूनम् इति रूपं न भवति द्यूतम् इति भवति तत्र तकारस्य नकारादेशः न भवति तेन द्यूतक्रीडा इत्यादिकं वयं वदामः खलु तत्र किम् अस्ति तप्रत्ययः एव दिवधातोः परन्तु तत्र किमस्ति तत्र तकारस्य नकारादेशः न भवति कारणं तत्र विजिगीषार्थः अस्ति विजिगीषार्थः अस्ति विजेतुमिच्छा तर्हि वयम् एकवारं तत्र रूपं पश्यामः तस्य प्रक्रियां पश्यामः एवमस्ति तत्र दिवधातोः दिवधातु अस्ति दिवधातोः तप्रत्ययस्य त इति अवशिष्यते तप्रत्ययस्य दिव त इति भवति दिवधातु निष्ठा इति सूत्रेण तप्रत्ययः अनुबन्धलोपे दिव त इति तिष्ठति दिव त इति स्थिते तत्र एकं सूत्रमस्ति छ्वोः षूडनुनासिके इति एकं सूत्रं तद् वयम् इतः पूर्वं दृष्टवन्तः इति मन्ये किं सूत्रमस्ति छ्वोः दर्शयामि सूत्रं दर्शयामि अहं न स्मरामि इतः पूर्वम् आगतं वा इति छ्वोः एतत् सूत्रमस्ति छ्वोः षूडनुनासिके इति सूत्रमस्ति तत्र छ्वोः षूडनुनासिके च अनन्तरं व इति छ इत्येतस्य सतुक्कस्य वकारस्य च स्थाने यथासंख्यं शूटः इत्येतौ आदेशौ भवतः इति अस्ति शूटौ इति वकारस्य स्थाने ऊठ इति आदेशः भवति ऊठादेशः भवति वकारस्य ऊठ भवति तर्हि तत्र सतुक्कस्य छस्य वस्य च क्रमात् छ ऊठ इति भवति इति उक्तम् एतत् पश्यतु सतुक्कस्य तुकागमसहितस्य छस्य अनन्तरं वस्य च क्रमाद् ऊठादेशो भवति अनुनासिकौ क्वौ छलादौ च किङिति इति कित् प्रत्ययः परे अस्ति अत्र कित् अस्ति इति कृत्वा तत्र किं भवति इदानीं
तत्र वकारस्य स्थाने ऊठ इति भवति। ऊठ मध्ये ठ इत्यस्य लोपः भवति। तर्हि किं भवति? दि अनन्तरम् उ इति भवति, तदनन्तरं ता भवति। यदा ऊठ ऊठ भवति तर्हि ऊठ मध्ये अनुबन्धलोपे दि वकारस्य स्थाने ऊकारः, तदनन्तरं त इति दि ऊ त इति भवति। तदनन्तरं पुनः किं भवति? तत्र इको एणचि इति यणादेशः भवति। यणादेशः भवति चेत् एवं भवति। द्यू द्यू अनन्तरं ता भवति। इदानीं द्यूता इति स्थिते दिवो अविजिगीषायाम् इति सूत्रेण तत्र तकारस्य स्थाने नकारः भवति। नकारः भवति चेत् द्यून इति भवति। द्यून। तस्मात् सुप्रत्ययः, सुप्रत्यये ऋत्वे विसर्गे द्यून, द्यूनः इति रूपं भवति। एवं द्यूनः इत्यर्थः। द्यूनः द्यूनः इत्युक्ते यदा स्तुतिं कृतवान् इति, स्तुतिः कृता इति वा तादृशार्थे भवति। तत्र कोऽपि वा अर्थः क्रीडा, क्रीडितः द्यूतः, क्रीडा अस्ति, व्यवहारः अस्ति, द्युति, मोद, स्वप्न, गति, एषु सर्वेषु अर्थेषु कर्म भूतकालप्रयोगः भवति द्यूनः इति। विजिगीषायां तु द्यूतम् इत्यपि उक्तं। विजिगीषायां तु द्यूतं। किमर्थं? विजिगीषार्थे तकारस्य नकारादेशः न भवति। तत्र तु केवलम् एतदेव रूपं भवति। एतावत्पर्यन्तमेव भवति। एतावत्पर्यन्तमेव भवति। द्यूत इति भवति। तस्मात् सुप्रत्ययः भवति। तर्हि तत्र एव द्यूत इति भवति। द्यूतः अथवा द्यूतः इति शब्दः भवति। द्यूतं वा नपुंसकलिङ्गे अस्ति। द्यूतासु इति अमादेशपूर्वरूपे नपुंसकलिङ्गे अस्ति। द्यूतम् इति रूपं भवति। एवं भवति द्यूतं। विजिगीषायां तस्मात् द्यूतक्रीडा इत्यादि प्रयोगः भवति इति। एवं प्रयोगः। एतावदेव तत्र वक्तव्यमस्ति। तदनन्तरं पुनः अग्रे वयं गच्छामः। अग्रिमं सूत्रमस्ति अस्माकं। किं सूत्रमस्ति? निर्वाणो अवाते इति सूत्रमस्ति। निर्वाणो अवाते इति सूत्रमस्ति। निर्वाणः अवाते इति तत्र पदच्छेदः। निर्वाणः अवाते इति पदच्छेदः। निर्वाणः इति प्रथमा एकवचनं, अवाते इति सप्तमी एकवचनं। अवाते न वातः अवातः, न वातः अवातः तस्मिन् इति अवाते इति तस्य विग्रहवाक्यं। न वातः अवातः तस्मिन् इति अवाते इति भवति। न तत्पुरुषः। निर्वाणः इति प्रथमान्तम्, अवाते इति छेदः। तत्र अवाते इति छेदः। अवाते इति छेदः इति सूत्रकारः एव स्वयं तत्र निर्वाणः अवाते इति पदद्वयम् अस्ति इति तत्र सिद्धान्तकौमुदीकारः स्वयमेव तत्र प्रतिपादयति। सन्देहः मास्तु इति कृत्वा निर्वाणो अवाते इति स्वयमेव वदति। अवाते इति पदच्छेदः, वाते इति न, अवाते इति पदच्छेदः। निपूर्वात् धातोः निष्ठातस्य नत्वं स्यात् वातश्चेत् कर्ताना। अर्थात् तत्र अवाते निरपूर्वकवातशब्दः। निरपूर्वकवातशब्दः। निर्वात इति तिष्ठति। निर्वातः निर्वाणः, निरपूर्वकवातः इति निर्वाणः इति शब्दः भवति। यदा निष्ठातकारस्य नकारादेशः भवति, यदि वातशब्दः कर्ता न भवति चेत्, वातशब्दः कर्ता न भवति चेत्, तत्र वातः इति कर्ता कर्तृर्थे नास्ति चेत् तत्र किं भवति? तत्र तकारस्य स्थाने नकारादेशः भवति इति उक्तं। यदा निर्वाणः इत्युक्ते तत्र निर्वाणः इति अग्निः इत्यर्थः। निर्वाणः तत्र वातः कर्ता नास्ति।
वातः कर्ता नास्ति, वातः इति भवति चेत् निर्वातः इत्येव रूपं भवति। कर्ता यदि ओरिजिनल वायुः वातः इति भवति तर्हि वायुः यदि शान्तः जातः इत्यर्थे निर्वातः इति प्रयोगः भवति। तत्र वातः कर्ता भवति। निर्वाणः इत्यत्र मुनिः इत्यर्थः। निर्वाणः एकः अर्थः मुनिः, अपरः अर्थः अग्निः। वायुरहित शांत अग्निः इति निर्वाणः। निर्वाण शब्दः प्रसिद्धः। मुनिः इत्यर्थे निर्वाण शब्दः प्रसिद्धः। तस्य यः निर्वाणं प्राप्तवान् इति निर्वाणः इति शब्दः प्रसिद्धः अस्ति। अग्निः मुनिः वा इति निर्वाणः। निर्वाणः इति अग्निः अथवा मुनिः इत्यर्थे तत्र प्रयोगः भवति। तत्र निः पूर्वात्, निर इति उपसर्गपूर्वात् धातोः वातेः, निः इति उपसर्गपूर्वात् वातेः निष्ठातस्य नत्वं स्यात्। वातश्चेत् कर्ता न, वातः कर्ता यदि नास्ति चेत् इति अस्ति। निर्वाणः इति निस्पूर्वात् वातेः उत्तरस्य निष्ठातकारस्य नकारः निपात्यते, न चेत् वाधाधिकरणः वा इत्यर्थः भवति इति। पश्यतु, नि इत्युपसर्गपूर्वकः वाय् धातुः विनाशे वर्तते, उपरमे च। तस्मिन् धात्वर्थे यदि वायुः कर्ता तदा नत्वं न भवति। पश्यतु, निरित्युपसर्गपूर्वो वा धातुः विनाशे वर्तते अथवा उपरमे च इति अर्थद्वये निर्वातः इति शब्दः भवति। तस्मिन् धात्वर्थे यदि वायुः कर्ता, तस्मिन् धात्वर्थे यदि वायुः कर्ता तदा नत्वं न। यदि वायुः कर्ता नास्ति तर्हि नत्वं भवति। वनिर्वाणो अग्निः मुनिः वा इति एवमस्ति। तत्र मनोरमायां विवरणं दत्तमस्ति। अस्तु, नाम स्पष्टमस्ति निर्वाणः इति। निर इति उपसर्गः, निर इति तत्र कथं भवति? निर्वाणः इति शब्दः भवति। निर अनन्तरं वा गतिगन्धनयोः इति धातु, वा धातु इतः पूर्वं दृष्टं भ्वादयो धातवः इति वयं जानीमः। वा धातु कस्मिन् अर्थे भवति? गतिगन्धनयोः। भुवादयः धातवः इत्यत्र वयं भूसदृशाः, भूप्रभृतयः वासदृशाः इति वयं वदामः खलु। तर्हि वा इति वा गतिगन्धनयोः इति धातुः अस्ति। निर प्लस वा। निर अधिकं वा इति भवति। वा गतिगन्धनयोः अभवत्, तस्मात् तप्रत्ययः अनुबन्धलोपे त। तर्हि मिलित्वा इदानीं किं भवति? निर्वात इति भवति। निर्वातशब्दः। निर्वातशब्दे इदानीं किमुक्तं तत्र? यदि अयं शब्दः तत्र वातः कर्ता नास्ति चेत् तकारस्य नकारः भवति। अत्र कर्ता तकारः नास्ति, कर्ता नास्ति। तेन कारणेन तत्र निर्वाणो अवाते इति सूत्रेण निष्ठा तकारस्य स्थाने नकारादेशः भवति। नकारादेशः भवति चेत् निर् वा न इति भवति। तस्य नकारस्य णत्वं भवति। नकारस्य णत्वं भवति चेत् निर्वाण इति शब्दः भवति। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य पुनः ऋत्वे विसर्गे निर्वाणः इति रूपं भवति। निर्वाणः, निर्वाणः इति शब्दः। यदि वायुः यदि कर्ता भवति, वातः यदि कर्ता भवति, निर्वातः इति प्रयोगः भवति। वातेतु, वातेतु निर्वातः
वाते तु निर्वातः इति भवति। वाते तु निर्वातः, वाते तु निर्वातः इति अस्ति। एवं प्रयोगः भवति इति तत् समाप्तम् इदानीं। तत्र पुनः अग्रे वयं गच्छामः। तदनन्तरं पुनः अग्रिमं सूत्रं शुषः कः। इतः परम् इदानीं पर्यन्तं तकारस्य नकारादेशः आसीत्। इतः परं कुत्रचित् भिन्नभिन्नवर्णाः अपि आदेशरूपेण भवन्ति। भिन्नभिन्नवर्णाः अपि आदेशरूपेण भवन्ति। तेषां विषये इदानीं प्रतिपादनं भवति तत्र अग्रे। तत्र प्रथमम् अस्ति शुषधातु। शुषधातोः विषये वदति। तत्र शुषधातोः तत्र किमस्ति? शुषधातोः कः इति उक्तम्। शुषः कः। शुषः कः अष्टमाध्यायस्य द्वितीयपादस्य सूत्रमस्ति। एतत् सर्वं कृत्प्रकरणस्थसूत्राणि न सन्ति। एतत् सर्वम् अष्टमाध्यायस्य त्रैपादिकसूत्राणि त्रिपाद्याम् अस्ति। त्रिपाद्यां सन्ति एतानि सूत्राणि। अष्टमाध्यायस्य द्वितीयपादे इदानीम् अस्माकं चलति। सामान्यतः सर्वाणि सूत्राणि, अन्यथा तृतीय अध्याये वयम् आस्म। शुषः कः, शुषधातु, निष्ठातः नः इति अनुवर्तते। निष्ठातः नः इति अनुवर्तते। तत्र किं भवति? शुषेः शुषधातोः उत्तरस्य निष्ठातकारस्य ककारादेशः भवति इति अस्ति। शुषशोषणे इति धातुः अस्ति। शुषशोषणे शुष्कः वृक्षः इत्यादि प्रयोगः भवति खलु। शुष्कः इति तप्रत्ययान्तः शब्दः। शुष्कः इति तप्रत्ययान्तः शब्दः। शुष रदाभ्यां निष्ठातो नः इति सूत्रात् निष्ठातः नः इति अनुवर्तते। क्षम्यतां, निष्ठातः इति अनुवर्तते। तकारस्य स्थाने ककारः। नः इति नास्ति अनुवृत्ति, परन्तु अत्र अनुवृत्ति लिखितमस्ति। अनुवृत्ति नास्ति, ककारः भवति। शुषः निष्ठातः कः स्यात् इति अस्ति। शुषेः धातोः उत्तरस्य निष्ठातकारस्य ककारादेशः भवति इति सूत्रार्थः। शुषः परस्य निष्ठातस्य कः स्यात् इति फलितम् इति बालमनोरमा। शुषधातु शुषशोषणे इति दिवादिगणधातुः अस्ति। दिवादिगणे अस्ति शुषधातु शुषशोषणे। शुष्यति, शुष्यतः, शुष्यन्ति इति तत्र भवति। भगवद्गीतायां सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते इति तं श्लोकम् अत्र दत्तमस्ति। शुष्यति इति प्रयोगः। तर्हि शुषधातु शुषधातु अस्ति। शुषधातोः तप्रत्ययः तप्रत्ययानुबन्धलोभे त इति अवशिष्यते। इदानीं शुष इत्यस्य स्थाने किं भवति? ककारस्य स्थाने अनेन सूत्रेण ककारादेशः भवति। ककारादेशः भवति चेत् शुष्क इति भवति। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य ऋत्वे विसर्गे शुष्क इति भवति। शुष्क इति भवति, शुष्कः इति भवति। शुष्कः इति भवति। अग्रिमं सूत्रं तावदेव तत्र वक्तव्यमस्ति। पच धातोः वः। पच धातोः अनन्तरं यः तप्रत्ययः भवति तस्य तकारस्य स्थाने वकारादेशः भवति इति अग्रिमं सूत्रं। पचो वः इति अस्ति। शुषः कः इव सेम्
पचो वः पचः वः इति द्विपदं सूत्रं निष्ठातः इति अनुवर्तते। निष्ठातकारस्य स्थाने किं भवति तत्र पचेः काशिकार्थं पश्यतु पचेः धातोः उत्तरस्य निष्ठातकारस्य वकारादेशः भवति इति अस्ति। वकारादेशः भवति। पच धातु वयम् इतः पूर्वं दृष्टवन्तः, तेन तद् द्रष्टव्यम् इति नास्ति। तत्र पश्यतु पच पच इति धातु तप्रत्ययः पच धातु तप्रत्ययः। तत्र किं भवति पच धातोः तप्रत्यये पचो वः इति सूत्रेण तत्र वकारः भवति। वकारः भवति चेत् किं भवति पच अनन्तरं व इति भवति। पच व इति भवति। चोः कुः इति सूत्रेण चकारस्य स्थाने कुत्वं भवति। कुत्वं भवति चेत् किं भवति पक अनन्तरं व इति भवति। मिलित्वा पक्व तदनन्तरं सुप्रत्ययः तदा पक्वः इति रूपं भवति। सुप्रत्ययरुत्ते विसर्गे पक्वः इति रूपं भवति। पचेः निष्ठायां किं रूपम् इति प्रसिद्धम् एकदा किं वदामः, यदा महाभाष्यस्य सन्दर्भे एका कथा अस्ति। कथाकथनस्य इदानीं समयः नास्ति। काचित् कथा अस्ति। तत्र एव ब्रह्मरक्षः कस्यचित् वृक्षस्य उपरि पृच्छति इति, अतः ये गच्छन्ति पचेर्निष्ठायां किं रूपम् इत्यादिकम्। अस्तु, नाम यदा समयः भवति अग्रिमम् अस्ति। अग्रिमं सूत्रमस्ति पचो वः अभवत्। तदनन्तरं क्षायो मः इति अस्ति। क्षायो मः धातु अस्ति। कः धातु अस्ति क्षै क्षये इति धातु अस्ति। क्षये क्षै इति धातु अस्ति। एकवारं पश्यामः। क्षये इति धातु भ्वादिगणे भवति। तत्र क्षायति क्षायतः क्षायन्ति क्षायसि क्षायतः क्षायथ इति भवति रूपं। तत्र यदा तस्य क्षयः इत्यर्थे तत्र प्रयोगः भवति क्षै धातु। तर्हि क्षायः इत्युक्ते क्षै धातोः इत्यर्थः। क्षायः इत्युक्ते अत्र पश्यतु काशिका क्षै धातोः उत्तरस्य निष्ठातकारस्य मकारादेशः भवति। क्षै धातु मकारादेशः। क्षामः क्षामवान् इति तप्रत्यये क्षामः क्तवतु प्रत्ययः क्षामवान् इति प्रयोगः भवति क्षै धातोः। सिद्धान्तकौमुद्यां विशेषतया अर्थः नास्ति। मालमनोरमायां क्षये इत्यस्मात् परस्य निष्ठा तस्य महः स्यात् इत्यर्थः क्षामः इति तत्र दत्तमस्ति। क्षै इति धातु। क्षै धातोः तप्रत्ययः क्षैत इति स्थिते तत्र किं भवति आदेश उपदेशे अशिति इति सूत्रं स्मर्तव्यम्। ऐकार आदेश एचन्दः धातवः भवन्ति चेत् आकारादेशः भवति इति भवन्तः जानन्ति। तर्हि ऐकारस्य स्थानेक्षा इति भवति। सा भवति आदेश उपदेशे अशिति। आदेश उपदेशे अशिति इति सूत्रेण इदानीम् अनेन क्षायोमः इति सूत्रेण तकारस्य स्थाने नकारादेशः भवति। तर्हि क्षाम इति भवति। क्षाम अधिकं तत्र सु तदनन्तरं क्षाम क्षामः इति क्षामः इति यदा क्षामः इति यदा वयं यदा मेघदूते अस्ति खलु मध्ये क्षाम इत्यादि प्रयोगः भवति।
अग्रिमं सूत्रम् इतोपि अग्रिमं सूत्रमस्ति अग्रिम समानमेव प्रकरणं प्रचलति तत्र क्षम्यतां तत्र सूत्रसङ्ख्या तत्र षष्ठाध्यायस्य अस्ति यः प्रपूर्वस्य इति अस्ति अत्र सम्प्रसारणविधायकं सूत्रमस्ति स्त्यः प्रपूर्वस्य इति अग्रिमं सूत्रं स्त्यः प्रपूर्वस्य स्त्यः प्रपूर्वस्य इति अस्ति तत्र प्रपूर्वो यस्य सः इति प्रपूर्वः तस्य प्रपूर्वस्य इति अस्ति प्रपूर्वो यस्य सः प्रपूर्वः तस्य प्रपूर्वस्य इति बहुव्रीहिसमासः तत्र किमस्ति तत्र धातु अस्ति ष्ट्यै इति मूलधातु अस्ति स्त्यै इति भवति तदनन्तरं तत्र अनुवृत्ति अस्ति निष्ठायां सम्प्रसारणम् इति निष्ठायाम् इति वर्तते सम्प्रसारणम् इति च स्त्यै ष्ट्यै शब्दसङ्घातयोः इति उक्तं तत्र सूत्रार्थं पश्यामः स्त्या इतः पश्यतु स्त्या इत्यस्य प्रपूर्वस्य धातोः निष्ठायां परतः सम्प्रसारणं भवति इति अस्ति स्त्या इत्यस्य प्रपूर्वस्य अर्थात् प्रा उपसर्गपूर्वक स्त्या इत्यस्य धातोः निष्ठायां परतः सम्प्रसारणं भवति इति उक्तम् इति एकः विषयः जातः इत्युक्ते सूत्रार्थः स्पष्टः प्रा उपसर्गपूर्वक स्त्या धातोः सम्प्रसारणं भवति निष्ठाप्रत्यये परे तत्र एकः विषयः जातः तदनन्तरं तत्र तावदेव तस्मिन् सूत्रे वक्तव्यम् अग्रिमसूत्रमस्ति तदनन्तरं पुनः वयम् अग्रे गच्छामः अग्रिमसूत्रानन्तरं तस्य किं वदति उदाहरणं दर्शयति तत्र प्रस्थितः इत्यादि उदाहरणमस्ति प्रस्त्यो अन्यतरस्याम् इति सूत्रमस्ति तत्र पश्यतु स्त्यः पूर्वस्य इति सूत्रम् अभवत् प्रास्त्यः सम्प्रसारणं स्यात् निष्ठायाम् अग्रिमं सूत्रमस्ति प्रस्त्यो अन्यतरस्याम् इति सूत्रं प्रस्त्यो अन्यतरस्याम् इति प्रस्त्यः अन्यतरस्याम् इति द्विपदं सूत्रं प्रस्त्यः इत्युक्ते प्रापूर्वक प्रा उपसर्गपूर्वक स्त्या धातोः इत्यर्थः प्रस्त्यः तस्य पञ्चमी एकवचनं प्रस्त्यः इति प्रस्त्या इत्यस्य पञ्चमी एकवचनं प्रस्त्यः प्रपूर्वात् स्त्यै धातोः कृत आत्वस्य अर्थात् मूलतः वस्तुतः धातु स्त्यै अस्ति पुनः आदेश उपदेशे अशिति इति सूत्रेण तत्र आकारः क्रियते कृत आत्वस्य स्त्या धातोः कृत आत्वस्य स्त्यै धातोः पञ्चमी एकवचनमस्ति प्रस्त्यः कृत आत्वस्य इति कृतः मूलतः धातुः भवति स्त्यै ततोपि मूलतः ष्ट्यै इति अस्ति परन्तु तत्र ष्ट्यै इति अस्ति ततः पुनः षकारस्य सकारः भवति धात्वादेः सकारः धात्वादेः शः सः इति अस्ति सः टकारः यदि सकारः भवति चेत् टकारः तकारः भवति ष्ट्यै इति स्त्यै इति भवति ष्ट्यै इति स्त्यै इति भवति तदनन्तरं स्त्यायति स्त्यायतः स्त्यायन्ति इति तत्र किमस्ति ष्ट्यै शब्दसङ्घातयोः इत्यर्थे धातुः अस्ति ष्ट्यै
स्त्यै इति स्त्यै शब्दसङ्घातयोः इति। तर्हि तत्र किं भवति इति उक्तं निष्ठातस्य मह वा स्यात् विकल्पेन मकारविधायकं सूत्रमेतत्। अनुवृत्ति अस्ति मा क्षायो मह इति सूत्रात् मा इति अनुवर्तते, निष्ठातः इति अनुवर्तते। तर्हि किं भवति प्रपूर्वात् स्त्यायतेः उत्तरस्य निष्ठातकारस्य अन्यतरस्यां मकारादेशः भवति, विकल्पेन मकारादेशः भवति। प्रपूर्वात् स्त्यायतेः उत्तरस्य निष्ठातकारस्य अन्यतरस्यां मकारादेशः भवति। तावदेव तत्र वक्तव्यमस्ति। विकल्पेन मकारः भवति। किं किं भवति इति पश्यामः। प्र उपसर्गः, स्त्यै धातु, स्त्यै धातु क्तप्रत्ययः, क्तप्रत्यय अनुबन्धरूपे त इत्येव करोमि। प्रास्त्यै इति स्थितं। तर्हि प्रथमं स्त्यः प्रपूर्वस्य इति सूत्रमस्ति। स्त्यः प्रपूर्वस्य इति सूत्रेण तत्र किं भवति? प्रथमं तत्र स्त्यै इत्यस्य सम्प्रसारणं भवति, यकारस्य सम्प्रसारणं भवति। यकारस्य सम्प्रसारणं भवति चेत् तत्र किं भवति? प्र त इति भवति, स्त इति भवति। यकारस्य सम्प्रसारणं भवति चेत् इकारः भवति, तदनन्तरं तत्र ऐकारः अस्ति एव, तदनन्तरं त एवं भवति। पश्यतु, प्र स्त्यै इत्यस्य स्त इति भवति। यकारस्य स्थाने सम्प्रसारणं भवति, इकारः भवति। ऐ इति अस्ति तत्र, स्त्यै इत्यस्य ऐ, तदनन्तरं निष्ठातकारः। इदानीं सम्प्रसारणाच्च इति सूत्रेण पूर्वरूप एकादेशः भवति। पूर्वरूप एकादेशः भवति चेत् प्र त प्रस्त इ ऐ न भवति पुनः, कारणम् इ ऐ मिलित्वा पूर्वरूप एकादेशः भवति। तर्हि त इति भवति। तदा किम् अभवत्? इदानीं मिलित्वा प्रस्थित इति भवति। इदानीं हलः इति एकं सूत्रमस्ति। हलः इति सूत्रं वयं पठितवन्तः। हलः इति सूत्रेण तत्र किं भवति? इकारस्य दीर्घः भवति। इकारस्य दीर्घः भवति चेत् प्रस्थ अनन्तरं इ अनन्तरं त इति भवति। मिलित्वा प्रस्थित इति भवति। प्रस्थित इति भवति। इदानीं तस्य तकारस्य स्थाने किं भवति? प्रस्त्यो अन्यतरस्याम् इति सूत्रम्। एतेन सूत्रेण प्रस्त्यो अन्यतरस्याम् इति सूत्रेण विकल्पेन मकारादेशः भवति। विकल्पेन मकारादेशः भवति चेत् किं भवति? प्रस्तीमः इति रूपं भवति। प्रस्तीम इति रूपं भवति। तस्मात् सुप्रत्ययस्य कृते विसर्गे प्रस्तीम इति रूपं भवति। यदि तकारस्य मकारादेशः न भवति, वैकल्पिकनियमः यदि तत्र न भवति, तर्हि तत्र किं भवति?
म क्षम्यतां प्रस्तीत इति भवति प्रस्तीतः इति रूपं भवति एवं रूपद्वयं भवति प्रस्तीमः इत्यपि रूपं भवति प्रस्तीतः इत्यपि रूपं भवति इति रूपद्वयं तत्र प्रस्तीमः प्रस्तीतः इति रूपद्वयं भवति तत्र एवं एवं सः विषयः अत्र सम्पन्नः प्रस्त्यो अन्यतरस्याम् इति सूत्रम् अत्र समाप्तम् अग्रिमं सूत्रम् अनुपसर्गात् फुल्ल क्षीप कृशोल्लाखाः इति अग्रिमं सूत्रम् अनुपसर्गात् फुल्ल क्षीप कृशोल्लाखाः इति अग्रिमं सूत्रमस्ति पश्यतु सूत्रमेवमस्ति अनुपसर्गात् इति उक्तम् उपसर्गरहित के धातवः तत्र सन्ति फल क्षीब कृश उत्पूर्वक उत्तुपसर्गपूर्वक लाघ धातु चत्वारः धातवः उपसर्गरहित फल धातु क्षीप धातु कृश धातु अनन्तरम् उत् उपसर्गपूर्वक लाघ धातोः क्तप्रत्ययस्य क्रमशः भुल्ल क्षीप कृश उल्लाघ एतेषां शब्दानां निपातनं क्रियते यदा भुल्लः इत्यत्र किं भवति भुल्लः इत्यत्र निष्ठातकारस्य लकारः निपात्यते भुल्लः पश्यतु भुल्ल क्षीप कृश उल्लाघ इत्येते निपात्यन्ते न चेत् उपसर्गात् उत्तरा भवन्ति यदा तत्र पश्यतु भुल्ला इति निफला विशरणे इत्येतस्मात् धातोः उत्तरस्य निष्ठातकारस्य लकारः निपात्यते तत्र एवमस्ति एकैकशब्दं पश्यामः वयं तत्र निफला इति फुल्लः निष्ठातकारस्य लत्वं निपात्यते इति उक्तं पश्यतु निफला इति धातु फुल्लः इति तत्र भवति निष्ठातस्य लकारं फला निफला इति धातु धातुमेकवारं पश्यामः पश्यतु निफला विशरणे इति यदा एतादृश अर्थे अस्ति फलधातु विशरणे इति फलति फलति फलतः फलन्ति फलति फलतः फलन्ति इति तथा सिद्धरूपं भवति तस्य फलधातु अस्ति निष्ठातकारः भवति च तत्र एवमस्ति एकं सूत्रम् इदानीं पश्यतु एवं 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 धातुपरिचयः प्रक्रियां पश्यामः कथं भवति भवन्तः जानन्ति फुल्लः इति भुल्ल कुसुमित द्रुमदल शोभिनी वगैरे तादृशप्रयोगाः भुल्ले शब्दः एतस्मात् धातोः भवति शब्दः नूतनः शब्दः नास्ति तत्र किं भवति फलधातुः भवति खलु फलविशरणे इति अस्ति तत्र किं भवति फल इति भवति फल इति धातु भवति निष्ठातकारः फल इति भवति एकं सूत्रमस्ति तत्र ति च इति एकं सूत्रं ति च एकवारं पश्यामः ति च इति सूत्रमस्ति पश्यतु तकारादौ प्रत्यये परतः चरफलोः अकारस्य उकारादेशः भवति इति अस्ति
केभ्यः चरधातु फलधातु एतेभ्यः निष्ठा प्रत्ययः यदि परे अस्ति तकारः निष्ठा न तकारादौ प्रत्यये परतः तकारादि प्रत्ययः यदि परे अस्ति चरधातु अनन्तरं फलधातु यदा चरधातु भवति चुर् भवति फलधातु अस्ति चेत् भुल् भवति तप्रत्यये परे तकारादि प्रत्यये परे तर्हि ति च इति सूत्रम् एतत् सूत्रं सप्तमाध्यायस्य चतुर्थपादस्य सूत्रमस्ति तेन सूत्रेण अत्र किं भवति पश्यतु अत्र फल इत्यस्य अकारस्य उकारः भवति तर्हि किं भवति फुल इति भवति तदनन्तरं ता इदानीं निष्ठा तकारस्य लत्वं निपात्यते निष्ठा तकारस्य किं निपात्यते तकारस्य स्थाने लकारः निपात्यते निपातनेन किं भवति फु फुल्ल इति शब्दः भवति तस्मात् सुप्रत्ययः सुप्रत्यये रुक्ते विसर्गे फुल्लः इति फुल्लः इति रूपं भवति फुल्लः इति तत्र प्रथमं रूपं भवति तर्हि तवतु एकदेशस्यापि इदं निपातनम् इष्यते इत्यपि उक्तं तत्र अर्थात् तत्र किमस्ति तवतु एकदेशस्य अपि इदं निपातनं कारणं तत्र यदा वस्तुतः एवं नियमः अस्ति खलु तकारादि प्रत्यये भवति चेत् तवतु इत्यस्यापि तकारादि अस्ति खलु तवतु प्रत्यये अपि किम् अवशिष्यते तत्र भल धातु यदि अस्ति तत्र तवतु प्रत्ययः भवति तवत् इति भवति तर्हि तत्रापि अयं नियमः भवति तवत् भुल्लवत् इति भवति भुल्लवत् इति भवति तर्हि तत्र सुप्रत्यये भुल्लवान् इति प्रयोगः भवति भुल्लवान् इति प्रयोगः भवति अर्थात् तत्रापि तवतु प्रत्यये परे अपि एतद् भवति तवतु तवतु एकदेशस्य तवतु इति एकदेशः अस्ति खलु ता तवत् इति तवतु प्रत्ययस्य अपि एकदेशः अस्ति ता कारणं तप्रत्ययः भवति चेत् पूर्णं ता एव अस्ति यदा पश्यतु ता इति अस्ति चेत् किं भवति एकपूर्ण तकारादि अस्ति परन्तु तत्र किमस्ति तवतु प्रत्ययः अस्ति चेत् तस्य एकदेशः तकारः तवद् इत्यस्य एकदेशः तकारः भवति अर्थात् तस्य एकः वर्णः तकारः भवति तर्हि उभयतापि एतद् भवति तकार प्रत्यये परेपि भवतु तकारः एकदेशः भवति चेदपि भवतु उभयत्रापि तत्र एवं शब्दः निपात्यते भुल्लः इत्यपि प्रयोगः अस्ति भुल्लवान् इत्यपि प्रयोगः अस्ति तत्र निष्ठातकारस्य लकारादेशः भुल्लवान् इति परन्तु तत्र अग्रिमरूपेषु किञ्चित् भेदः अस्ति अग्रिमरूपेषु किञ्चित् अस्ति क्षीपादिषु तु तप्रत्ययस्यैव तलोपः भवति तत्र लोपः अस्ति तकारस्य लोपः अस्ति तकारस्य लोपः भवति इदानीम् अत्र लकारादेशः सर्वं निपातितरूपाणि तत्र किं पश्यामः एकैकं पश्यामः यदा तत्र तस्य असिद्धत्वात् प्राप्तस्य तोभावश्च निपात्यते तत्र विषयद्वयमस्ति किं किमस्ति क्षीपादिषु तप्रत्ययस्यैव लोपः तवतु इति एकदेशतकारस्य लत्वनिपातनं केवलं भुल्लवान् इत्यत्र अस्ति अन्यत्र क्षीप आदिषु तप्रत्ययस्य तकारस्यैव ग्रहणं भवति तप्रत्ययस्य तकारस्यैव ग्रहणं भवति तेन किं न भवति यदा अग्रिम उदाहरणेषु तप्रत्ययस्य लोपः निपातितः अस्ति यदा उदाहरणाय पश्यामः वयं धातुः अस्ति क्षीप धातुः क्षीपः इत्युक्ते मत्तः इत्यर्थः मधुपानेन मत्तः यः भवति सः क्षीपः
क्षीबधातु क्षीबधातु मदे इति अस्ति क्षीबते क्षीबेते क्षीबन्ते क्षीबसे क्षीबेते क्षीबध्वे क्षीबे क्षिपावहे क्षिपामहे इति आत्मनेपदी क्षीबधातु क्षीबधातु मदः मत्तः इत्यर्थः मद्यपानः वा अथवा तादृशमपि एकक्षणं तर्हि क्षीब इति अस्ति क्षीब इति अस्ति क्षीबधातोः कथं भवति इति पश्यामः तदनन्तरम् अन्यविवरणम् अहं करिष्यामि तत्र पश्यतु तत्र क्षीबधातोः तत्र क्षीबधातु अत्र किं भवति अत्र तकारस्य लोपः निपात्यते तकारलोपः निपात्यते तकारस्य लोपः निपात्यते चेत् क्षी ब अनन्तरम् अ इति भवति एवम् अत्र तकारलोपः निपातितः अस्ति तकारलोपः निपातितः अस्ति तकारलोपः निपातितः चेत् इदानीं क्षीब क्षीब इति सुप्रत्ययऋत्वविसर्गे क्षीपः इति रूपं भवति क्षीपः इति रूपं भवति इदानीं विषयः एवमस्ति क्षीपः इति रूपं भवति तर्हि तत्र तकारलोपः कुत्र भवति तवतु प्रत्यये परे भवति वा तत्र यदा पूर्वं वयं यदा भुल्लः इत्यत्र तकारस्य लकारः तवतु प्रत्ययेपि कृतः अनन्तरं तप्रत्ययेपि कृतः तद्वत् अत्र न भवति अत्र केवलं क्षीवादिषु तु तप्रत्ययस्यैव तकारलोपः अन्यत्र नास्ति इति तत्र अस्ति तर्हि अत्र पश्यामः वयं क्षीपः इति अभवत् तदनन्तरम् एकं वाक्यम् अस्ति तस्य असिद्धत्वात् प्राप्तस्य इटः अभावश्च निपात्यते इत्यपि अस्ति तत्र किमस्ति क्षीबत इति तकारस्य लोपनिपातनं कृतम् तदनन्तरं तत्र तेन कारणेन किं भवति तत्र क्षीबत इति स्थिते तत्र तकारस्य लोपनिपातनमस्ति तदनन्तरं त्रैपादिक असिद्धम् इद वलादिलक्षण इट्टपि तत्र न भवति इति तस्य आशयः क्षीपादिषु तस्य असिद्धत्वात् कस्य असिद्धत्वात् तकारस्य असिद्धत्वात् तकारलोपस्य तस्य असिद्धत्वात् तत्र किं भवति त्रैपादिकमस्ति खलु तत् सूत्रं त्रैपादिकं सूत्रमस्ति त्रिपाद्यामस्ति सूत्रं त्रिपाद्यां सूत्रमस्ति इति कृत्वा किं भवति एकक्षणम् 8 to 55 त्रिपाद्यां सूत्रमस्ति इति कृत्वा तत्रापि किं न भवति असिद्धमस्ति वलादिलक्षण इट् भवितुमर्हति तत्र किमर्थं पश्यतु अत्र त अस्ति एष तकारस्य निपातेन लोपः निपातितः लोपः एतत् सूत्रं कुत्र अस्ति त्रिपाद्याम् अस्ति त्रिपादी सपाद सप्ताध्यायीं प्रति असिद्धा त्रिपादिस्थ सूत्राणि सपाद सप्ताध्यायीं प्रति असिद्धा तर्हि आर्धधातुकस्य इड्वलादेः इति सूत्रं सपाद सप्ताध्यायीस्थं सूत्रम् आर्धधातुकस्य इड्वलादेः इति सूत्रं कुत्र आगच्छति सपाद सप्ताध्यायी तर्हि अनेन सूत्रेण यः तकारलोपः निपातितः सः तकारलोपः आर्धधातुकस्य इड्वलादेः इति सूत्रस्य दृष्ट्या नास्ति तर्हि आर्धधातुकस्य इड्वलादेः इति सूत्रस्य दृष्ट्या अत्र तकारः एव अस्ति तत्र तकारस्य लोपः जातः इति नास्ति तेन कारणेन अत्र किं भवितुम् अर्हति इट्टु प्रत्ययः भवितुम् अर्हति कः इट्टागमः भवितुम् अर्हति अत्र पश्यतु अत्र इट्टागमः भवितुम् अर्हति इति कथा इट्टागमः
भवितुम् अर्हति, न भवति, भवितुम् अर्हति, तदेव अहम् अत्र लिखितवान्, एवं लिखितवान्। इट्ट आगमः अत्र भवितुम् अर्हति। केन सूत्रेण? आर्धधातुकस्य इड्वलादेः इति सूत्रेण भवितुम् अर्हति। केन कारणेन? यदि अ अस्ति चेत् न भवति, कारणं वलादिप्रत्ययः नास्ति। अ इति वलादिप्रत्ययः नास्ति, कारणं वलादिप्रत्ययः इति हयवर्ट् इति वा इति आरभ्य हल् पर्यन्तं वल्, अ इति तत्र न अन्तर्भवति। परन्तु इदानीं समस्या का इत्युक्ते आर्धधातुकस्य इड्वलादेः इति सूत्रेण अत्र तकारलोपः जातः एव नास्ति। तकारः अस्ति, तकारः अस्ति चेत् इट् भवत्येव। तकारः तु अर्थात् तकारः तु वलादि अस्ति। तर्हि अत्रत्य यः इट् प्रत्ययः तस्यापि किं भवति इति इटः अभावः च निपात्यते। इटः अभावः च अर्थात् इट् न भवति इत्यपि अत्र किं करोति? निपात्यते। इत्युक्ते अत्र निपातनद्वयं। किं किं निपातनद्वयं? तकार लोपः इति एकं निपातनं, द्वितीयं तु ईड अभावः, ईड अभावः च द्वितीय निपातनम्। ईड अभावः, ईड अभावः इति विषयद्वयम् अत्र किं करोति? अत्र निपात्यते। अनेन अस्मिन् उदाहरणे किं किमस्ति? तकारलोपः अपि निपात्यते, अनन्तरम् ईड अभावः च निपात्यते। अत्र निपातनद्वयमस्ति इति कथनस्य आशयः। एकं तु तप्रत्ययस्य तकारस्य लोपः निपात्यते, तदनन्तरम् आर्धधातुकस्य इड्वलादेः इति सूत्रेण यः इडागमः भवितुमर्हति तदपि तस्य अभावः अपि निपात्यते इति विषयद्वयम् अत्र चर्चितम्। तावदेव तत्र वक्तव्यमस्ति। किञ्चित् दीर्घं विवरणं जातं। तदनन्तरं पुनः कृशः इति उदाहरणं। कृशः, तत्र कृशतनुकरणे इति कृशधातु, कृशतनुकरणे वयम् इतः पूर्वं दृष्टवन्तः। कृशतनुकरणे इति धातु तत्र किं भवति? कृश इति कृश, कृशधातु, कृशधातोः तत्र मूलधातु कृश इति अस्ति। कृशधातु तनुकरणे इति धातु तप्रत्ययः। एवमेवम् अत्रापि किं भवति? कृश, कृश इति भवति। कृश अनन्तरं तकारस्य लोपः अकारः भवति, तकारलोपः निपात्यते। एवं सर्वं समानं। तत्र पुनः कृश सुप्रत्यये ऋत्वविसर्गे कृशः इति रूपं भवति। सुप्रत्यये ऋत्वविसर्गे कृशः इति। तर्हि कृश धातोः तप्रत्ययान्तः शब्दः अस्ति कृशः इति। कृशः इति तप्रत्ययान्तः शब्दः। इदानीं पुनः अग्रिमं तत्र उदाहरणमस्ति उल्लाखः। नीरोगः इत्यर्थे उल्लाखः इति प्रयोगः भवति। तत्र लाघृधातु उत उपसर्गपूर्वक लाघृधातुः। लाघृधातुं पश्यामः वयं। ला इति अस्ति, लाघ्र सामर्थ्ये इति धातुः अस्ति। लाघ्र सामर्थ्ये मूलतः लाघ इति अवशिष्यते। लाघते, लाघेते, लाघन्ते, लाघसे, लाघेते, लाघध्वे, लाघे, लाघावहे, लाघावहे इति अस्ति। इति लाघधातु। लाघधातोः किं भवति? लाघधातोः तत्र किम् उदाहरणं तत्र अस्ति? उल्लाखः इति अस्ति। तत्र उद उपसर्गपूर्वक लाघधातु। तत्र किं भवति? उद उद उत्त उपसर्गः अस्ति। उत्त उपसर्गः अस्ति। किं भवति? मूलतः उत्त अस्ति। उत्त उपसर्गपूर्वक
ला लाघ धातु उत्तुपसर्गपूर्वक लाघ धातु तस्मात् त। इदानीं किं भवति उत् तत्र जलां जशोन्ते इति सूत्रेण उद भवति, उद भवति, अनन्तरं ला भवति, अनन्तरं घ भवति, लाघ धातु, अनन्तरं त। इदानीं पश्यतु दकारस्य स्थाने तोर्लि इति सूत्रं सन्धि सन्धि सन्धिप्रकरणं स्मरन्तु। तोर्लि इति सूत्रेण तत्र किं भवति दकारस्य स्थाने लकारः भवति, तर्हि उल ला घ उल्लाघ ता इति भवति, मिलित्वा उल्लाघ। इदानीं एतस्य स्थाने किं भवति तकारस्य लोपः, तकारलोपः तत्र निपात्यते, उल्लाघ आ मिलित्वा उल्लाघ इति भवति। तस्मात् सुप्रत्ययः सुप्रत्यये ऋत्वे विसर्गे उल्लाघः इति रूपं भवति। उल्लाघः इत्युक्ते नीरोगः इत्यर्थः। उल्लाघशब्दस्य अर्थः सः उल्लाघः अस्ति इत्युक्ते सः इदानीं नीरोगः अस्ति इत्यर्थः। उल्लाघः उल्लाघौ उल्लाघः इति तत्र तावदेव वक्तव्यमस्ति। इदानीं वयम् अत्र तिष्ठामः। आचार्य अत्र एकः प्रश्नः वर्तते। अत्र तोर्लि इत्युक्तं भवता उल्लाघ त इति स्थिते अत्र लकारपरकत्वं रक्षितं खलु तोर्लि इत्यस्य कृते। किमिति उल्लाघ तवर्गस्य स्थाने भवति खलु लकारादेशः। हा तर्हि तवर्गस्य स्थाने तल्लयः इत्यत्र यथा कृतं लकारे परे भवति, अत्र लकारपरकत्वं तु नास्ति। उद ला अस्ति खलु। तत्र उपसर्गे प्रवर्तते तत्। हाँ चलति न आम् उपसर्गस्यापि तवर्गस्य लकारे परे संहितायां परसवर्णः स्यात् भवति। पश्यतु तवर्गस्य लकारे पश्यतु तवर्गस्य लकारे परे संहितायां परसवर्णः भवति इत्यर्थः भवति। एवम् आम् धन्यवादः। काशिकां शान्तिमन्त्रेण हा शान्तिमन्त्रेण अत्र अलङ्कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।